వారణాసి పర్యటనలో భాగంగా ప్రధాని మోడీ గంగా హారతి సమర్పిస్తున్నారు. లైవ్ లో చూద్దాం. వేళాయాం శుభపుణ్యతిథౌ గోత్రనామః సమస్త దేశవాసినాం प्रतिनिधिभूतोऽहम आत्मनः श्रुते स्मृति पुराणोक्त वेदोक्त शास्त्रोक्त पुण्यफल्य प्राप्त्यर्थम शरीरे आरोग्यता प्राप्त्यर्थम सर्वत्र यश विजय कीर्तिलाभादि प्राप्त्यर्थम विशेषतः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मां कश्चित् दुःखभाग् भवेत् इति कामनयाः श्रीगङ्गादेवी सुप्रसन्नार्थं च अद्य बहुभिः ब्राह्मणैः सह मातेश्वरी गंगा देवी पूजनम् अहं करिष्ये। तत्रादौ निर्विघ्नतासनसिद्ध्यर्थम आदौ गणेशयम्बिकयोः स्मरणं च करिष्ये। ॐ मङ्गलानां द्वा गणपति गुंहवामहे प्रियाणां द्वा प्रियपति गुंहवामहे निधीनां द्वा निधिपति गुंहवामहे वसो मम आहमजानि गर्भदम त्वमजासि गर्भदम् अम्बे अम्बिके बालिके न मानयति कश्चन सस्त्य स्वागः सुभद्रिकां कम्बेलवासिनीं ध्यानं समर्पयामि श्रीगणेशाम्बिकाभ्यां नमः। मातेश्वरी गंगा देवी पूजनम् अथ ध्यानम् नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै निहता प्रणता स्मतां ध्याये ध्यानं समर्पयामि मातेश्वरी गंगा देव्यै नमः। एतानि पाद्यम् अर्घ्यं मुखे आत्मनियं सर्वाङ्गे स्नानीयं जलं समर्पयामि यथ पयस्नानम्। ॐ पयः पृथिव्यां पयवो खदे घुपय दिव्यन्तरिक्षे पयोधाः पयस्वदेः प्रदिशः सन्तु मह्यम्। पयस्नानं समर्पयामि मातेश्वरी गंगा देव्यै नमः। पयस्नानं ते शुद्ध्योदकस्नानम्। ॐ देवस्य त्वा सवितुः प्रसवे बाहुभ्यां पोषणो हस्ताभ्यां शुद्ध्योदकस्नानीयं जलं समर्पयामि मातेश्वरी गंगा देव्यै नमः। गन्धाक्षतपुष्पाणिम् ॐ गन्धद्वारां दुराधरसां नित्यपुष्टां गणेशणीम् ईश्वरीं सर्वभूतानां दामिहो वह्वये श्रियाम् अक्षण्णमीमदन्तसवप्रिया अधूखदा स्तोखद स्वभानवो विप्राणविष्ठयामति जोजान्विन्द्रदे हरे ओखदेः प्रतिमो तथवां पुक्पवदेः प्रसूवरेः अथवा इव सजिद्वारेर्पेरुधा पारैष्वः काण्डात् काण्डात् प्ररोहन्ति परुघः परुघस्परि एवानो दुर्भे प्रदनुसहद्रेण सदेन च नमो बिल्मिने जगवजिने च नमो पर्मिने च परुधिने च नमः। श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च इदं विस्तुर्विजग्रमेत्रे धानि दधे पदम् समूढमसि अपाग्गुसुरे स्वाहा। गन्धाक्षतपुष्पाणिं दुर्वाङ्कुराणि बिल्वपत्राणि वा तुलसीदलानिं समर्पयामि मातेश्वरी गंगा देव्यै नमः। ॐ अहिरिव भोगैः व्रजेति बाहुञ्जाय हेतिं परिबाधमानः हस्तगणो विश्वाभ्ययुणानि विद्वान् पुमान् पुमाग्गुसम्परिबाधुविश्वदः सिन्धोरिव प्राध्वणे सुधनासोपादप्रमीयः पदयं दिजिह्वाः दृतस्य धारा अरुघोणपाजी काष्ठाभिन्दण्डोर्मिभिः पिण्वमाणः सौभाग्यद्रव्याणि सिन्दूराभूषणम् समर्पयामि मातेश्वरी गंगा देव्यै नमः। नैवेद्यमा ॐ नाभ्या आसीदं दारिक्षग्गो शेष्णोर्द्यवुः समवर्तदा बुद्ध्याम्भो मृदिता श्रोत्रार्धधा लोकां अकल्पयं न नैवेद्यं निवेदयामि निवेद्यां ते ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा। ब्रह्मणे नमः। मध्ये मध्ये पाणियमुत्तराभूषणं जलं समर्पयामि हस्तौ प्रक्षालनम् आरारदिक्यम ज्वालामालिन्यै नमः। ह्रीं रत्नेश्वर्यै नमः। शरभोपचारार्थे गन्धाक्षतपुष्पाणिं समर्पयामि। ॐ इदग्गुं हविः प्रजननं मे अस्तु दशवीरग्गुं सर्वगणग्गो स्वस्तायै आत्मसनि प्रजासनि पशुसनि लोकसन्न्यभयसनि अग्नेः प्रजां बहुलं मे करोत्वन्नं पयोरेतो अस्मासु दत्ता कर्पूरगौरं करुणावतारं
संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि कदलीगर्भसम्भूतं कर्पूरं सुप्रदीपिकाम् आरारदिग्यमहं कुरु मे वस्य मे वरदा भव कर्पूरनिराञ्जनं समर्पयामि जलेन शीतलीकरणं पुष्पै देवताभिवन्दनम् आरोग्यार्थे आत्माभिवन्दनं परमात्माभिवन्दनम् आरारदिग्रहणं हस्तौ प्रक्षालनम् मन्त्रपुष्पाञ्जलिः ओम यज्ञेन यज्ञमयं देवास्तानि धर्माणि प्रथमान्यासन्ना तेहनागं महिमाणः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः गङ्गातरङ्गरमणीय जटाकलापं गौरी निरन्तर विभूषित वामभागं नारायण प्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम् गंगा गंगेति यो ब्रूयात् योजनानां सदैरपि मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति नाना सुगन्धि पुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्तं गृहाण परमेश्वरी मन्त्रपुष्पाञ्जलिं समर्पयामि मातेश्वरि गङ्गादिव्यै नमः ॐ जे तीर्थानि प्रचरन्ति श्रीकास्तानि गङ्गिनः ते खाग्मुसहस्रयो जने वधन्वा निदन्मसि नमः सर्वितार्थाय जगदाधारहितवे साष्टाङ्गोऽयं प्रणम्यस्तु प्रयत्नेन मया कृता अन्यथा शरणं नास्ति त्वमेवा शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वरी हस्ते जलं गृहीत्वा अनेन कृतार्जनेन पूजनेन मातेश्वरि गंगा देवी पूजन प्रियतां नमः सत्याः सन्तु यजमानस्य कामाः बोलिए गंगा माता की जय नमः पार्वती पदये हर हर महादेव।